श्री गुरुभ्यो नमः। राधा माधव आदर्श संस्कृत महाविद्यालये व्याख्यानमाला इयं मणिप्रभा नामाख्या आरब्धा अस्ति। तत्र इदं पञ्चमं व्याख्यानं पञ्चमे दिने चलति। तत्र वयं पूर्वत्र किम् अधीतवन्तः तदेकदा दृष्ट्वा अग्रिमं भागं प्रति गच्छामः। पूर्वम् अथ योगानुशासनम् इत्यतः आरभ्य योगस्य लक्षणं चित्तवृत्तिनिरोधः इति दृष्टं। ततः अनन्तरं पञ्चवृत्तयः दृष्टाः, प्रमाणविपर्यय विकल्प निद्रा स्मृतयः इति। तासां पञ्चवृत्तीनां निरोधं कृत्वा समाधिं प्रति, सम्प्रज्ञातसमाधिं प्रति कानि तानि साधनानि इति जिज्ञासायां सूत्रमारब्धम् अभ्यासवैराग्याभ्यां तन्निरोधः इति। तर्हि अभ्यासो नाम कः, वैराग्यं नाम किम् इत्येतत् द्रष्टुम् अग्रिमाणि सूत्राणि आरभ्यन्ते। तत्र अभ्यासो नाम कः इति पृष्टे तत्र स्थितौ यत्नोऽभ्यासः इति सूत्रम् आरब्धम्। तत्र नाम तयोर्मध्ये इत्यर्थः। तयोर्मध्ये नाम अभ्यासवैराग्ययोर्मध्ये। अभ्यासवैराग्ययोर्मध्ये अभ्यासो नाम रजस्तमो वृत्तिशून्यस्य चित्तस्य या स्थितिः एकाग्रता इति स्थितिः, तस्यां कार्यायां तां स्थितिं प्राप्तुं यानि साधनानि वर्तन्ते, यमनियमादीनि साधनानि, तद्विषयः प्रयत्नः अर्थात् अनुष्ठानम् एव अभ्यासः इति उच्यते। अर्थात् इतोप्येकदा वदामि, अभ्यासवैराग्ययोर्मध्ये अभ्यासो नाम चित्तस्य एकाग्रता स्थितिः या वर्तते, रजस्तमो वृत्तिशून्या या स्थितिः वर्तते, चित्तस्य एकाग्रता इति स्थितिः, तां स्थितिं प्राप्तुं यानि साधनानि, यमनियमादीनि साधनानि, तेषां तद्विषयः यः प्रयत्नः, अर्थात् प्रयत्नः नाम अनुष्ठानं, तदेव हि अनुष्ठानमत्र अभ्यासः इति कथ्यते। तत्र अभ्यासः इत्युक्ते अन्येषु अपि ग्रन्थेषु किं किं कथितमस्ति इत्येकदा अस्माभिः परिशीलयितुमपि शक्यते। पुनः पुनः संशीलनम् इत्यपि अभ्यासः। एकस्मिन्नेव विषये पुनः पुनः प्रत्ययाभ्यासः अभ्यासः। एकप्रकार असकृदुक्तिः अभ्यासः। समाने विषये ज्ञानानाम् अभ्यासवृत्तिः अभ्यासः। एक विषय अनेक विज्ञानोत्पादः अभ्यासः। एवं रूपेण अन्येषु अपि ग्रन्थेषु अभ्यासो नाम कः इत्येतत् कथितम्। तर्हि अत्र अभ्यासो नाम कः इत्युक्ते, एकाग्रता इति या स्थितिः चित्तस्य वर्तते, तां स्थितिं प्राप्तुं यानि साधनानि वर्तन्ते, यमनियमादीनि साधनानि, तद्विषयः यः प्रयत्नः अर्थात् अनुष्ठानं, तदेव हि अभ्यासः इति अभ्यासस्य लक्षणम् अस्माभिः दृष्टम्। तत्र स्थितौ यत्नोऽभ्यासः इति। ततः अनन्तरम् एकः प्रश्नः आयाति, अनादिरूपेण अस्माभिः कृतानि यानि कर्माणि, तानि कर्माणि अस्मान् रजो तमो वृत्तिषु एव नयति। तर्हि तत्र एतादृशः यः अभ्यासः, यमनियमादीनाम् अनुष्ठानरूपः यः अभ्यासः वर्तते, तादृश अभ्यासेन एकाग्रता इति स्थितिः कथं वा प्राप्तुं शक्यते इति प्रश्ने, तदानीम् अभ्यासः अपि एतादृशः भवेत् इत्येतद् वक्तुम् अग्रिमं सूत्रमिदम् आरब्धम्। स तु दीर्घकाल नैरन्तर्य सत्कारासेवितः दृढभूमिः इति। सः इत्यस्य अभ्यासः इत्यर्थः। सः अभ्यासः कीदृशः भवेत् इत्युक्ते, दीर्घकालं तपो ब्रह्मचर्य विद्याश्रद्धारूपसत्कारेण नैरन्तर्येण च आसेवितः दृढभूमिः सन् भवेत्। तादृशः अयम् अभ्यासः किं कर्तुं शक्नोति, एकाग्रता इति स्थितिं प्रापयितुं शक्नोति। तर्हि अभ्यासः अपि ईदृशः अभ्यासः स्थितिप्रापकः वर्तते इति अत्र अवगन्तुं शक्यते। दीर्घकालम्, एकदा वयं तपः कुर्मः,
एकदा वयं ब्रह्मचर्यस्य अनुष्ठानं कुर्मः, एकदा एव विद्यां अधीमहे, एकदा एव श्रद्धां कुर्मः, एतावता एव अलं भवति इति नैव आशयः। यच्च अस्माभिः क्रियते, तपः वा ब्रह्मचर्या वा विद्या वा श्रद्धा वा, सा नैरन्तर्येण भवेत्, निरन्तररूपेण भवेत्, मध्ये कापि विच्छित्तिर्न स्यात्। तथा रूपेण आसेवितः दृढसंस्कारः सन् अयम् अभ्यासः भवेत् इत्ययं विषयः अत्र अभ्यासस्य विषये उक्तः अस्ति। ततः अनन्तरम् इतोप्यपरं साधनमस्ति वैराग्यम् इति। वैराग्यं नाम किम् इति पृष्टे दृष्टानुश्रविक विषय वितृष्णस्य वशीकारसंज्ञा वैराग्यम्। वैराग्यम् इति पदस्य अर्थं तु वयं जानीमः। विरागस्य भावः वैराग्यम् इति। विरागो नाम, रागः नाम इच्छा इत्यर्थः। इच्छायाः अभावः, इच्छायाः अभावः एव विरागः, तस्य भावः वैराग्यम्। अर्थात् विरागस्य भावः वैराग्यम्, अर्थात् इच्छां यत्र वयं न कुर्मः तथा रूपः भावः एव वैराग्यम्। तत् वैराग्यं नाम किमित्येतद् अन्येषु ग्रन्थेषु अपि एवं रूपेण स्पष्टं। दोषदर्शनाद् विषयत्यागे इच्छा वैराग्यम्, भोग अनभिषङ्गः वैराग्यम्, तत्त्वज्ञानात् विषयदोषदर्शनात् भवति यत् तदु वैराग्यम्। तच्च वैराग्यं शमदमानन्तरं शब्दद्वारा मोक्षहेतुश्च भवति इति विवेकचूडामणौ अपि अस्माभिः द्रष्टुं शक्यते। तर्हि इदं वैराग्यम् एतादृशम्। तत्र दृष्टेषु विषयेषु अदृष्टेषु विषयेषु च तृष्णायाः अभावः एव वैराग्यम्। तत्र किं दृष्टविषयाः अदृष्टविषयाः इति पृथक् विभागः किमर्थः? दृष्टविषयाः इत्युक्ते अन्नपानादयः दृष्टाः विषयाः, अदृष्टविषयाः इत्युक्ते स्वर्गादयः विषयाः। एतेषु सर्वेषु अपि दृष्ट अदृष्टविषयेषु दोषाः सन्ति। केते दोषाः? विनाशः। एते सर्वेपि विषयाः दृष्टाः वा अदृष्टाः वा एतावत्पर्यन्तं ये कथिताः ते सर्वेपि एकस्मिन् काले नश्यन्ति एव इति आकारक दोषाः अस्ति इत्याकारकः अभ्यासः। अनन्तरं परितापः, तस्मात् सकाशात् एतेभ्यः दृष्टेभ्यः वा अदृष्टेभ्यः विषयेभ्यः अस्माकं परितापः एव जायते, दुःखमेव जायते इति कृत्वा च अभ्यासेन यः साक्षात्कारः, सः साक्षात्कारः एव वितृष्णा, तृष्णायाः अभावः। तादृश वितृष्णस्य वशीकार संज्ञा एव वैराग्यम् इति वैराग्यं नाम कथितम्। तर्हि एवम् अभ्यासः वैराग्यं च संप्रज्ञात समाधौ किं भवति? साधनं भवति। ततः अनन्तरं विद्यते एवं साधनानि कथयित्वा ततः तत् साध्यं निरूपयति संप्रज्ञातम्। संप्रज्ञातमिति साध्यं, तच्च साध्यं संप्रज्ञातं चतुर्विधं भवति। किं तत् चातुर्विध्यम् इति पृष्टे वितर्क विचार आनंद अस्मिता रूपानुगमात् संप्रज्ञातः इति सूत्रम्। तत्र वितर्कः, विचारः, आनन्दः, अस्मिता अनुगमात् सवितर्कः एकः संप्रज्ञातः समाधिः, सविचारः इति अपरः समाधिः, सानन्दः इति अपरः समाधिः, सास्मिता इति अपरः समाधिः। तर्हि वितर्कः इति एकः साक्षात्कारः। तादृश वितर्कात् वितर्केण सह जायमानः यः समाधिः, सः समाधिः सवितर्कः समाधिः, सविचारः समाधिः, सानन्दः समाधिः, अनन्तरं सास्मिता समाधिः इति कथ्यते। को नाम वितर्कः, कः नाम विचारः, का नाम अस्मिता, कः नाम आनन्दः इत्येवं पश्यामः एकदा। तत्र स्थूल विषयान् आदाय सूक्ष्म विचारं प्रत्यनुधावनं क्रियते। तत्र योगी स्थूलमेव शालाग्रामादिकं यद्वर्तते तत्र ध्यानेन यत् साक्षात् करोति सः वितर्कः। तादृश स्थूलस्य प्रपञ्चस्य कारणं यद्वर्तते पञ्चतन्मात्रादिकं, तस्य सूक्ष्मस्य पञ्चतन्मात्रादिकस्य ध्यानेन साक्षात्कारः या जायते सः विचारः।
तदनन्तरम् इन्द्रियाणि स्थूलानि यानि सन्ति तस्य प्रकाशकत्वात् इन्द्रियाणि च सत्त्वरूपाणि तेभ्यः तानि च इन्द्रियाणि प्रकाशकत्वात् तेषां ध्यानेन यः साक्षात्कारः जायते सः आनन्दः तेषामपि कारणं यद्वर्तते बुद्धिः बुद्धिः पुरुषेण गृहीतृ एकीभूता सती सा अस्मिता इति भवति। तया अस्मितया यः साक्षात्कारः जायते सः अस्मिता इत्येव उच्यते। एवं स्थूल सूक्ष्म प्रपंचम आदाय अत्र वितर्क विचार आनंद अस्मिता इति संपाद्यते। तदनुगमात् संप्रज्ञात समाधिः चतुर्विधः इति कथितम्। तर्हि चतुर्विधः संप्रज्ञात समाधिः कः? सवितर्कः, सविचारः, सानन्दः, सास्मिता इति। एवं संप्रज्ञात समाधेः चातुर्विध्यं यथामति उक्त्वा अग्रिम भागः अस्ति असंप्रज्ञात समाधिः इति। तं विषयं वयम् अग्रिमकक्षायाम् अग्रिमव्याख्याने पश्यामः इत्युक्त्वा विरमामि। धन्यवादाः।